ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ ಬುಧವಾರದ ದಿನ ದೇವರನ್ನು ಆರಾಧಿಸುವ ದಿನ ಹಾಗಾಗಿ ಇಂದು ನಾವು ಶ್ರೀ ಮುದ್ಗಲ ಪುರಾಣದಿಂದ ತೆಗೆದುಕೊಂಡಿರುವ ಶ್ರೀ ದೇವರ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಹಾಗೂ ಅಪರೂಪದ ಮಂತ್ರವನ್ನು ಪಾರಾಯಣ ಮಾಡಿದ್ದೇವೆ ಈ ಮಂತ್ರದ ಹೆಸರು ಶ್ರೀ ಗಣೇಶ ಕೀಲಕ ಮಂತ್ರ ಈ ಮಂತ್ರವನ್ನು ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ಸರ್ವಾರ್ಥ ಅಂದರೆ ಬೇಡಿದ ಫಲವೆಲ್ಲ ದೊರೆಯುತ್ತದೆ ಸಕಲ ಕಾರ್ಯ ಸಿದ್ಧಿಯಾಗುತ್ತದೆ ಸಂಕಷ್ಟಗಳು ನಾಶವಾಗುತ್ತವೆ ಶತ್ರು ನಾಶವಾಗುತ್ತದೆ ರೋಗ ನಾಶವಾಗುತ್ತದೆ ಮತ್ತು ಸಮೃದ್ಧಿ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ ಇಂದಿನ ಮನೆಮದ್ದು ಹೀಗಿದೆ ಇಂದು ನಾವು ಅಜೀರ್ಣಕ್ಕೆ ಸರಳವಾದ ಮನೆಮದ್ದೊಂದನ್ನು ತಿಳಿಸಿಕೊಡುತ್ತಿದ್ದೇವೆ ಆಹಾರ ತಿನ್ನುವಾಗ ಆಹಾರವನ್ನು ಚೆನ್ನಾಗಿ ಅಗೆದು ತಿನ್ನಿ ಮತ್ತು ರಾತ್ರಿ ಮಲಗುವ ಮುನ್ನ ಒಂದು ಲೋಟ ಬಿಸಿ ನೀರಿಗೆ ಜೀರಿಗೆ ಪುಡಿಯನ್ನು ಸೇರಿಸಿ ಕುಡಿಯಿರಿ ಹೀಗೆ ಪ್ರತಿದಿನ ಮಾಡಿದರೆ ಅಜೀರ್ಣದ ಸಮಸ್ಯೆ ದೂರವಾಗುತ್ತದೆ ಬಂಧುಗಳೇ ನೀವು ಚಾನೆಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನೆಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರದ ಬೆಲ್ ಬಟನ್ ಒತ್ತಿ ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ ಮಂತ್ರಶ್ರವಣ ಮಾಡುವಾಗ ನಮೋ ಶ್ರೀ ಗಣೇಶ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಬಂಧುಗಳೇ ಮಂತ್ರಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ ಗಣೇಶ ಕೀಲಕಂ ವದ ಸರ್ವಾರ್ಥದಾಯಕಂ मन्त्रादीनां विशेषेण सिद्धिदं पूर्णभावतः गणेशकीलकं ब्रह्मन् वद सर्वार्थदायकम् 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 मन्त्रादीनां विशेषेण सिद्धिदं पूर्णभावतः गणेशकीलकं वद सर्वार्थदायकम् मन्त्रादीनां विशेषेण सिद्धिदं पूर्णभावतः गणेशकीलकं ब्रह्मन् वद सर्वार्थदायकम् मन्त्रादीनां विशेषेण सिद्धिदम् पूर्णभावतः गणेशकीलकं वद सर्वार्थदायकं मन्त्रादीनां विशेषेण सिद्धिदं पूर्णभावतः गणेशकीलकं ब्रह्मन् वद सर्वार्थदायकम् मन्त्रादीनां विशेषेण सिद्धिदं पूर्णभावतः गणेशकीलकं ब्रह्मन् वद सर्वार्थदायकं मन्त्रादीनां विशेषेण सिद्धिदं पूर्णभावतः गणेशकीलकं ब्रह्मन् वद सर्वार्थदायकम् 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 मन्त्रादीनां विशेषेण सिद्धिदम् पूर्णभावतः गणेशकीलकम् ब्रह्मन् वद सर्वार्थदायकम् मन्त्रादीनां विशेषेण सिद्धिदम् पूर्णभावतः गणेशकीलकम् ब्रह्मन् वद सर्वार्थदायकम् मन्त्रादीनां विशेषेण सिद्धिदम् पूर्णभावतः गणेशकीलकं वद सर्वार्थदायकम् मन्त्रादीनां विशेषेण सिद्धिदं पूर्णभावतः गणेशकीलकं ब्रह्मन् वद सर्वार्थदायकम् मन्त्रादीनां विशेषेण सिद्धिदं पूर्णभावतः गणेशकीलकं ब्रह्मन् वद सर्वार्थदायकं मन्त्रादीनां विशेषेण सिद्धिदं पूर्णभावतः गणेशकीलकं ब्रह्मन् वद सर्वार्थदायकम् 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 मन्त्रादीनां विशेषेण सिद्धिदम् पूर्णभावतः गणेशकीलकम् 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 ब्रह्मन् वद सर्वार्थदायकम् मन्त्रादीनाम् विशेषेण सिद्धिदम् पूर्णभावतः गणेशकीलकम् वद सर्वार्थदायकम् मन्त्रादीनाम् विशेषेण सिद्धिदम् पूर्णभावतः गणेशकीलकम् ब्रह्मन् वद सर्वार्थदायकम् मन्त्रादीनां विशेषेण सिद्धिदं पूर्णभावतः गणेशकीलकं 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 ब्रह्मन् वद सर्वार्थदायकम् मन्त्रादीनां विशेषेण सिद्धिदम् पूर्णभावतः गणेशकीलकम् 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 ब्रह्मन् वद सर्वार्थदायकम् मन्त्रादीनां विशेषेण सिद्धिदम् पूर्णभावतः गणेशकीलकं वद सर्वार्थदायकम् मन्त्रादीनां विशेषेण सिद्धिदं पूर्णभावतः गणेशकीलकं ब्रह्मन् वद सर्वार्थदायकम् मन्त्रादीनां विशेषेण सिद्धिदं पूर्णभावतः गणेशकीलकम् ब्रह्मन्वद सर्वार्थदायकम् मन्त्रादीनां विशेषेण सिद्धिदं पूर्णभावतः गणेशकीलकं ब्रह्मन् वद सर्वार्थदायकम् मन्त्रादीनाम् विशेषेण सिद्धिदम् पूर्णभावतः गणेशकीलकम् ब्रह्मन् वद सर्वार्थदायकम् मन्त्रादीनाम् विशेषेण सिद्धिदम् पूर्णभावतः गणेशकीलकम् ब्रह्मन् वद सर्वार्थदायकम् मन्त्रादीनां विशेषेण सिद्धिदं पूर्णभावतः गणेशकीलकं ब्रह्मन् वद सर्वार्थदायकम् मन्त्रादीनां विशेषेण सिद्धिदं पूर्णभावतः गणेशकीलकं ब्रह्मन् वद सर्वार्थदायकम् मन्त्रादीनाम् विशेषेण सिद्धिदम् पूर्णभावतः गणेशकीलकम् वद सर्वार्थदायकम् मन्त्रादीनाम् विशेषेण सिद्धिदम् पूर्णभावतः गणेशकीलकम् ब्रह्मन् वद सर्वार्थदायकम् मन्त्रादीनां विशेषेण सिद्धिदं पूर्णभावतः गणेशकीलकं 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 ब्रह्मन् वद सर्वार्थदायकम् मन्त्रादीनां विशेषेण सिद्धिदम् पूर्णभावतः गणेशकीलकं वद सर्वार्थदायकम् मन्त्रादीनां विशेषेण सिद्धिदम् पूर्णभावतः गणेशकीलकं ब्रह्मन् वद सर्वार्थदायकम् मन्त्रादीनां विशेषेण सिद्धिदं पूर्णभावतः गणेशकीलकं ब्रह्मन् वद सर्वार्थदायकम् मन्त्रादीनां विशेषेण सिद्धिदं पूर्णभावतः गणेशकीलकं ब्रह्मन् वद सर्वार्थदायकम् मन्त्रादीनां विशेषेण सिद्धिदम् पूर्णभावतः गणेशकीलकं वद सर्वार्थदायकम् मन्त्रादीनां विशेषेण सिद्धिदम् पूर्णभावतः गणेशकीलकं ब्रह्मन् वद सर्वार्थदायकम् मन्त्रादीनां विशेषेण सिद्धिदं पूर्णभावतः गणेशकीलकं ब्रह्मन् वद सर्वार्थदायकम् मन्त्रादीनां विशेषेण सिद्धिदं पूर्णभावतः गणेशकीलकं ब्रह्मन् वद सर्वार्थदायकम् मन्त्रादीनाम् विशेषेण सिद्धिदम् पूर्णभावतः गणेशकीलकम् वद सर्वार्थदायकम् मन्त्रादीनाम् विशेषेण सिद्धिदम् पूर्णभावतः गणेशकीलकम् ब्रह्मन् वद सर्वार्थदायकम् मन्त्रादीनां विशेषेण सिद्धिदं पूर्णभावतः गणेशकीलकं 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 ब्रह्मन् वद सर्वार्थदायकम् मन्त्रादीनां विशेषेण सिद्धिदम् पूर्णभावतः गणेशकीलकं वद सर्वार्थदायकम् मन्त्रादीनां विशेषेण सिद्धिदम् पूर्णभावतः गणेशकीलकं वद सर्वार्थदायकम् मन्त्रादीनां विशेषेण सिद्धिदं पूर्णभावतः गणेशकीलकं ब्रह्मन् वद सर्वार्थदायकम् मन्त्रादीनां विशेषेण सिद्धिदं पूर्णभावतः गणेशकीलकं ब्रह्मन् वद सर्वार्थदायकम् मन्त्रादीनाम् विशेषेण सिद्धिदम् पूर्णभावतः गणेशकीलकम् ब्रह्मन् वद सर्वार्थदायकम् मन्त्रादीनाम् विशेषेण सिद्धिदम् पूर्णभावतः गणेशकीलकम् ब्रह्मन् वद सर्वार्थदायकम् मन्त्रादीनां विशेषेण सिद्धिदं पूर्णभावतः गणेशकीलकं ब्रह्मन् वद सर्वार्थदायकम् मन्त्रादीनां विशेषेण सिद्धिदं पूर्णभावतः गणेशकीलकं ब्रह्मन् वद सर्वार्थदायकम् मन्त्रादीनाम् विशेषेण सिद्धिदम् पूर्णभावतः गणेशकीलकम् ब्रह्मन् वद सर्वार्थदायकम् मन्त्रादीनाम् विशेषेण सिद्धिदम् पूर्णभावतः गणेशकीलकम् ब्रह्मन् वद सर्वार्थदायकम् मन्त्रादीनां विशेषेण सिद्धिदं पूर्णभावतः गणेशकीलकं ब्रह्मन् वद सर्वार्थदायकम् मन्त्रादीनां विशेषेण सिद्धिदं पूर्णभावतः गणेशकीलकं ब्रह्मन् वद सर्वार्थदायकम् मन्त्रादीनाम् विशेषेण सिद्धिदम् पूर्णभावतः गणेशकीलकम् ब्रह्मन् वद सर्वार्थदायकम् मन्त्रादीनाम् विशेषेण सिद्धिदम् पूर्णभावतः गणेशकीलकम् ब्रह्मन् वद सर्वार्थदायकम् मन्त्रादीनां विशेषेण सिद्धिदं पूर्णभावतः गणेशकीलकं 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 ब्रह्मन् वद सर्वार्थदायकम् मन्त्रादीनाम् विशेषेण सिद्धिदम् पूर्णभावतः गणेशकीलकम् वद सर्वार्थदायकम् मन्त्रादीनाम् विशेषेण सिद्धिदम् पूर्णभावतः